आकाशः आकाशाद्वायुः वायोरग्निः अग्नेरापः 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 अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषो नरसमयः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयम् उत्तरः पक्षः अयम् आत्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति. அவ்வளவுதான் பண்ணுவோம் சுவாமி. ஓம் अन्नाद्वै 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 प्रजाः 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 प्रजायन्ते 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 प्रजाः प्रजायन्ते प्रजाः प्रजायन्ते प्रजाः प्रजायन्ते प्रजाः प्रजायन्ते अन्नाद्वै प्रजाः प्रजायन्ते अन्नाद्वै प्रजाः प्रजायन्ते अन्नाद्वै प्रजाः प्रजायन्ते अन्नाद्वै प्रजाः प्रजायन्ते. याः काश्च याः काश्च याः काश्च याः काश्च पृथिवीगश्रिताः पृथिवीगृश्रिताः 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 पृथिवीगश्रिताः पृथिवीगृश्रिताः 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 याः काश्च पृथिवीगश्रिताः याः काश्च पृथिवीगृश्रिताः याः काश्च पृथिवीगृश्रिताः याः काश्च पृथिवीगृश्रिताः अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगश्रिताः अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगृश्रिताः अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगृश्रिताः अन्नाद्वै प्रजाः प्रजायन्ते याः कश्च पृथिवीगृश्रिताः याः काश्च पृथिवीग याः काश्च पृथिवीगृश्रिताः। Correct. Okay, so अथो अन्नेनैव। अथो अन्नेनैव। अथो अन्नेनैव। अथो अन्नेनैव। अथो अन्नेनैव जीवन्ति। अथो अन्नेनैव जीवन्ति। अथो अन्नेनैव जीवन्ति। अथो अन्नेनैव जीवन्ति। याः काश्च पृथिवीगुश्रिताः अथो अन्नेनैव जीवन्ति। याः कश्च पृथिवीगिश्रिता। याः काश्च पृथिवीगिश्रिताः अथो अन्नेनैव जीवन्ति। Tho should go down. अथो अन्नेनैव जीवन्ति। याः काश्च पृथिवीगिश्रिताः अथो अन्नेनैव जीवन्ति। याः काश्च पृथिवीगिश्रिताः अथो अन्नेनैव जीवन्ति। अथैनत्। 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 अथैनदपि। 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 अपियन्त्यन्ततः। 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 अथैनदपियन्त्यन्ततः। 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 अथैनदपियन्ति। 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 अपियन्त्यन्ततः। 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 अथैनदपियन्त्यन्ततः। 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 अथो अन्नेनैव जीवन्ति अथैनदपि यन्त्यन्ततः। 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 अन्नगुंहि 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 अन्नगुंहि। भूतानां ज्येष्ठं भूतानां ज्येष्ठं भूतानां ज्येष्ठं भूतानां ज्येष्ठं। अन्नगुंहि भूतानां ज्येष्ठम्। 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 अन्नगुंहि, it should not go up. तस्मात् तस्मात् सर्वौषधमुच्यते। तस्मात् सर्वौषधमुच्यते। तस्मात् सर्वौषधमुच्यते। तस्मात् सर्वौषधमुच्यते। Not सर्वो, सर्वौ। तस्मात् तस्मात् सर्वौषधम्। तस्मात् सर्वौषधम्। तस्मात् सर्वौषधम्। तस्मात् सर्वौषधम्। सर्वौषधमुच्यते। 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 तस्मात् सर्वौषधमुच्यते। तस्मात् सर्वौषधमुच्यते। तस्मात् सर्वौषधमुच्यते। तस्मात् सर्वौषधमुच्यते। अन्नगुं हि भूतानां ज्येष्ठं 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 तस्मात् सर्वौषधमुच्यते। सर्वं वै सर्वं वै सर्वं वै सर्वं वै तेन्नमाप्नुवन्ति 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 तेन्नमाप्नुवन्ति। सर्वं वै तेन्नमाप्नुवन्ति। सर्वं वै तेन्नमाप्नुवन्ति। सर्वं वै तेन्नमाप्नुवन्ति। सर्वं वै तेन्नमाप्नुवन्ति। तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ति। अडियन्। तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ति। तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ति। तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ति। येन्नं ब्रह्मोपासते। येनं ब्रह्मोपासते। येनं ब्रह्मोपासते। येनं ब्रह्मोपासते। सर्वं वै तेन्नमाप्नुवन्ति। येन्नं ब्रह्मोपासते। सर्वं वै तेन्नमाप्नुवन्ति। येन्नं ब्रह्मोपासते। सर्वं वै तेन्नमाप्नुवन्ति। येनं ब्रह्मोपासते। सर्वं वै तेन्नमाप्नुवन्ति। येन्नं ब्रह्मोपासते। अन्नगुं हि भूतानां ज्येष्ठम्। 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 तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ति। येन्नं ब्रह्मोपासते। अन्नगुं हि भूतानां ज्येष्ठम्। अन्नगुं हि भूतानां ज्येष्ठम्। तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ति। येन्नं ब्रह्मोपासते। अन्नगुं हि भूतानां ज्येष्ठम्। अन्नगुं हि भूतानां ज्येष्ठम्। तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ति। येन्नं ब्रह्मोपासते। अन्नगुं हि भूतानां ज्येष्ठम्। अन्नगुं हि भूतानां ज्येष्ठम्। तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ति। येनं ब्रह्मोपासते। अन्नगुं हि भूतानां ज्येष्ठम्। अन्नगुम् अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगश्रिताः अथो अन्नेनैव जीवन्ति अथैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम्। अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगश्रिताः अथो अन्नैनैव जीवन्ति अथैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति तस्मात् सर्वोऽस्येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम्। अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगिश्रिताः अथो अन्नैनैव जीवन्ति अथैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम्। अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगिश्रिताः अथो अन्नैनैव जीवन्ति अथैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वां वै तेन्नमाप्नुवन्ति यन्नां ब्रह्मोपासते अन्नगुं येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम्। तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते अन्नाद् भूतानि जायन्ते अन्नाद् भूतानि जायन्ते अन्नाद् भूतानि जायन्ते। तस्मात् सर्वौषधमुच्यते अन्नाद् भूतानि जायन्ते। तस्मात् सर्वौषधमुच्यते अन्नाद् भूतानि जायन्ते तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते। जातान्यन्नेन। जातान्यानेन। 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 No. जातान्यन्नेन। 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 अन्नेन वर्धन्ते। अन्नेन वर्धन्ते। अन्नेन वर्धन्ते। अन्नेन वर्धन्ते। जातान्यन्नेन वर्धन्ते। जातान्यन्नेन वर्धन्ते। जातान्यन्नेन वर्धन्ते। जातान्यन्नेन वर्धन्ते। अन्नाद् भूतानि जायन्ते। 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 जातान्यन्नेन वर्धन्ते। अद्यतेति च भूतानि। अद्यतेति च भूतानि। अद्यतेति च भूतानि। अद्यतेति च भूतानि। अद्यतेति च भूत double one. अद्यतेति च भूतानि। अत्यतेत् चित्ति च भूतानि। अत्यतेत् च भूतानि। अत्यतेत् च भूतानि। तस्मादन्नं। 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 तदुच्यत इति। तदुच्यत इति। तदुच्यत इति। तदुच्यत इति। तस्मादन्नं तदुच्यत इति। तस्मादन्नं तदुच्यत इति। तस्मादन्नं तदुच्यत इति। तस्मादन्नं तदुच्यत इति। अद्यतेति च भूतानि। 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 तस्मादन्नं तदुच्यत इति। तस्मात् सर्वौषधमुच्यते। अन्नात् भूतानि जायन्ते। जातान्यन्नेन वर्धन्ते। अद्यतेति च भूतानि। तस्मादन्नं तदुच्यत इति। तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते, जातान्यन्नेन वर्धन्ते। अत्यतेति च भूतानि तस्मादन्नं तदुच्यत इति। तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते, जातान्यन्नेन वर्धन्ते। अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति। तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते, जातान्यन्नेन वर्धन्ते। अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति। तस्माद्वा एतस्मात्। तस्माद्वा एतस्मात्। तस्माद्वा एतस्मात्। तस्माद्वा एतस्मात्। ಮನೆಯವ್ರು ನಡ್ಸ್ಕೋ ಪ್ರಸಾದ. तस्माद्वा एतस्मात्। तस्माद् अन्नरसमयात्। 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 तस्माद्वा तस्माद्वा एतस्मादन्नरसमयात्। तस्माद्वा एतस्मादन्नरसमयात्। तस्माद्वा एतस्मादन्नरसमयात्। तस्माद्वा एतस्मादन्नरसमयात्। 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 अन्योन्तर आत्मा। अन्योन्तरात्मा। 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 आत्मा प्राणमयः। आत्मा प्राणमयः। आत्मा प्राणमयः। आत्मा प्राणमयः। अन्योन्तर आत्मा प्राणमयः। अन्योन्तरात्मा प्राणमयः। अन्योन्तरात्मा प्राणमयः। अन्योन्तरात्मा प्राणमयः। तस्माद्वा एतस्मादन्नरसमयात्। अन्योन्तर आत्मा प्राणमयः। तस्माद्वा एतस्मादन्नरसमयात् अयोन्तर आत्मा अन्योन्तर आत्मा प्राणमयः तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः। तेनैष पूर्णः। तेनैष पूर्णः। तेनैष पूर्णः। तेनैष पूर्णः। अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः। अन्योन्तरात्मा प्राणमयः तेनैष पूर्णः। तेनैष पूर्णः। अन्योन्तरात्मा प्राणमयः तेनैष पूर्णः। अन्योन्तरात्मा प्राणमयः तेनैष पूर्णः। Yes, continue. तस्मात् सर्वौषधमुच्यते। तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योऽन्तरात्मा प्राणमयः तेनैष पूर्णः। तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते जातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि। मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तरात्मा प्राणमयः तेनैष पूर्णः। तस्मात् सर्वौषधमुच्यते। अन्नाद् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तरात्मा प्राणमयः तेनैष पूर्णः। हरिः ओम्। हरिः ओम्। राधे कृष्ण। राधे कृष्ण स्वामी।